प्यारे भक्तों, आज का दिन इसलिए अत्यधिक महत्वपूर्ण हो जाता है क्योंकि आज बुधवार का दिन विघ्न विनाशक भगवान गणेश जी के दिन के साथ ही शीतलाष्टमी व्रत है। ऐसी मान्यता है कि जो शीतलाष्टमी बुधवार को पड़ जाती है उसे बहुत ही फलदायक माना जाता है। प्यारे भक्तों, भगवान गणेश जी को बुधवार का दिन बहुत ही प्रिय है। आज के दिन भगवान गणेश जी के मंत्र का जाप या श्रवण करने से भक्त का बुरा समय भी अच्छे समय में परिवर्तित हो जाता है। दुर्भाग्य भी सौभाग्य में बदल जाता है। बड़े से बड़ा संकट भी पल भर में दूर हो जाता है। धन दौलत ऐसे बरसता है जैसे सावन माह में पानी बरसता है। प्यारे भक्तों, भगवान गणेश जी को सभी देवी देवताओं में सर्वप्रथम पूजनीय माना जाता है। ऐसी मान्यता है कि जिस घर में भगवान गणेश जी की पूजा होती है उस घर में कभी कोई अमंगल नहीं होता है। इसीलिए किसी भी अनुष्ठान से पहले भगवान गणेश जी का मंत्रों के माध्यम से आवाहन किया जाता है, जिससे वह अनुष्ठान सफलतापूर्वक संपन्न होता है और उस अनुष्ठान का भक्त को संपूर्ण फल प्राप्त होता है। प्यारे भक्तों, अगर आप अपने जीवन से निराश हो चुके हो, चारों तरफ से समस्याओं ने घेर रखा है, सभी रास्ते बंद हो चुके हैं, कुछ भी समझ नहीं आ रहा है, तो आपको गजानन महाराज की शरण में चले जाना चाहिए। गजानन महाराज वही करेंगे जो आपके लिए अच्छा होगा। आपको सभी दुखों से तुरंत बाहर निकालेंगे। प्यारे भक्तों, आज हम आपको गजानन महाराज का जो महामंत्र बताने वाले हैं, उस मंत्र को धन वर्षा मंत्र के नाम से भी जाना जाता है। गजानन महाराज के इस मंत्र का सभी भक्तों को प्रतिदिन 108 बार श्रवण अवश्य करना चाहिए। यह महामंत्र आपके सभी मनोरथ पूर्ण करता है। प्यारे भक्तों, आइए भगवान गणेश जी के इस परम शक्तिशाली महामंत्र को कम से कम 108 बार श्रवण कर लेते हैं। लेकिन उससे पहले सभी भक्तों से एक प्यारा सा निवेदन है, वीडियो पसंद आए तो दिल से एक लाइक करना और इसी तरह के कल्याणकारी वीडियो आगे भी देखने के लिए हमारे चैनल मंत्र की विद्या को सब्सक्राइब करके कमेंट में जय गजानन महाराज, जय गणपति बप्पा जरूर लिखें। प्यारे भक्तों, मंत्र कुछ इस प्रकार है। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्मीशं। गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमेशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमेशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः।